तं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रः चतुर्भुजः इत्येवं नामानि वर्तन्ते। तत्रादौ लोकाध्यक्षः इति नाम लोकानाम् अध्यक्षः लोकाध्यक्षः लोको नाम भुवनं भुवनानि अथवा शरीराणि इत्याद्यनेके अर्थाः लोकशब्दस्य वर्तन्ते। लोक्यन्ते इति लोकाः इत्येव व्युत्पत्तिः। लोक्यन्ते इति लोकाः भुवनानि अथवा जनाः लोकदर्शने इति धातुः। लोकदर्शने इति धातोः कर्मणि घञ् प्रत्ययः लोक्यन्ते इति लोकाः भुवनानि इति वा जनाः इति वा अन्येपि अनेके अर्थाः तत्र तत्र सन्दर्भानुसारेण लोकशब्दस्य भवन्ति। अनन्तरम् अक्ष्णोति इति अक्षम् इन्द्रियं विषयान् व्याप्नोति। अक्ष्णोति इत्युक्ते विषयान् व्याप्नोति किम् इन्द्रियम् अक्षशब्दस्य इन्द्रियम् इत्यर्थः। अक्षु धातोः अच् प्रत्ययः लोकान् अक्षयति अध्यक्षयति अध्यक्षयति इत्यध्यक्षः अध्यक्षयति इत्यस्य प्रत्यक्षयति इत्यर्थः साक्षात् करोति इत्यर्थः। तत्र अधि इति योजनीयम्। अधिगतः अक्षैः अध्यक्षः प्रत्यक्षः अधिगतः ज्ञातः ज्ञातः अक्षैः यः सः अध्यक्षः प्रत्यक्षः लोकान् अध्यक्षयति प्रत्यक्षीकरोति इति लोकाध्यक्षः अथवा लोकानाम् अध्यक्षः इति लोकाध्यक्षः। अध्यक्ष इति लोकप्रसिद्धः अर्थः नियन्ता इति वा स्वीकर्तुं शक्यते। एवञ्च लोकानां नियन्ता इत्यर्थे लोकाध्यक्षः इति सुलभतया अर्थः अवगन्तुं शक्यते। लोकाध्यक्षाय नमः। एवं तुल्यरीत्या सुराः देवाः सुराणाम् अध्यक्षः सुराध्यक्षः सुराध्यक्षाय नमः। सुरशब्दः बहुवारं पूर्वम् आगतः पुनर्न व्याख्यायते। सुराणाम् अध्यक्षः सुराध्यक्षः सुराध्यक्षाय नमः। धर्मस्य अध्यक्षः धर्माध्यक्षः धर्माध्यक्षाय नमः इति तत्रापि तुल्यम्। धर्म इत्यपि पूर्वं व्याख्यातं। धृञ् धारणे इति धातोः मन् प्रत्ययः लोकस्य सर्वस्यापि धारणहेतुः स्थितिहेतुः इत्यर्थे धर्मशब्दः निष्पद्यते। धर्मस्य नियन्ता धर्मस्य प्रत्यक्षं द्रष्टा इत्यर्थे धर्माध्यक्षः इति भवति। धर्माध्यक्षाय नमः। अनन्तरं कृताकृतः इति कृताकृत इत्यत्र कृञ् धातोः कृतप्रत्यये कृतः इति न कृतः अकृतः इति नञ् समासे अकृतः इति रूपम्। एवञ्च कृतश्च अकृतश्च कृताकृतः इति विग्रहो वक्तव्यः। कृताकृताय नमः इति चतुर्थ्यन्तं प्रयोक्तव्यं। कृतश्च अकृतश्च इति उच्यमाने किं तात्पर्यं लभ्यते इति चेत् कृतं कृतो नाम कार्यम् इत्यर्थः कार्यपदार्थः। अकृतम् इत्युक्ते कारणम् इत्यर्थः स्वीकर्तव्यः। एवञ्च कार्यकारणरूपः कार्यरूपेण तत्कारणरूपेण च विद्यमानः यः भगवान् सः कृताकृतः इति स्तूयते इति वक्तव्यं। कार्यरूपेण कार्यप्रपञ्चरूपेण तत्कारणरूपेण च स्थितः भगवान् कृताकृतः कृतश्च अकृतश्च कृताकृतः तस्मै कृताकृताय। अनन्तरं चतुरात्मा चतुरात्मा इत्यत्र चत याचने चते याचने चतेः चतधातोः उरन् प्रत्ययः चतुर इति लभ्यते। आत्मशब्दस्तु पूर्वमेव बहुवारं व्याख्यातः। तर्हि चत्वारः आत्मानः यस्य सः चतुरात्मा इति विग्रहः। चत्वारः आत्मानः चत्वारः विभूतयः आत्मानः। सृष्ट्यारम्भकाले भगवतः विभूतयः चतुर्विधाः वर्तन्ते इति पुराणेषु प्रसिद्धिरस्ति। विशिष्य विष्णुपुराणे विभूतयो हरेरेताः जगत्
सृष्टिहेतवः जगतः सृष्टिहेतवः विष्णुर्मन्वादयः कालः सर्वभूतानि च द्विजः स्थितेर्निमित्तभूतस्य विष्णोरेताः विभूतयः रुद्रः कालान्तकात् अन्तकाद्याश्च समस्ताश्चैव जन्तवः चतुर्धा प्रलयायिताः जनार्दन विभूतयः जनार्दनस्य विभूतयः एताः भवन्ति इत्येवं पुराणेषु वर्तते। तत्र का विवक्षा इत्युक्ते सृष्ट्यर्थम् एते ये अपेक्ष्यन्ते ते अत्र विभूतिशब्देन गृहीताः। तर्हि चतुर्मुख ब्रह्मा एवं दक्षादयः अन्ये देवाः एवं कालः अन्ये च अखिलजन्तवः एते सर्वे भगवतः विभूतयः इति। एते सूक्ष्मरूपेण सृष्ट्यारम्भकाले भवन्ति, स्थूलरूपेण सृष्ट्यनन्तरं भवन्ति इत्येवम् एते एव अत्र आत्मानः विभूतयः इति गृहीताः। तथा च चत्वारः आत्मानः यस्य सः चतुरात्मा इति एवं रूपेण शब्दः निष्पन्नः। चतुरात्मने नमः इति वक्तव्यं। ततः परं चतुर्व्यूहः, अत्रापि चत्वारः व्यूहाः यस्य सः चतुर्व्यूहः, चतुर्व्यूहाय नमः इति प्रयोक्तव्यं। व्यूह इति कोऽर्थः इति चेत् व्यूह्यते इति व्यूहः, ऊह धातुः, ऊह वितर्के इति धातुः, ततः गणि प्रत्ययः ऊहः इति शब्दो लभ्यते। ऊह्यते इति ऊहः, वि इत्युपसर्गः व्यूहः, व्यूह्यते इति व्यूहः इति कर्तव्यं। तत्र भगवतः चत्वारो व्यूहाः पुराणेषु आगमेषु च प्रसिद्धाः भवन्ति। वासुदेवः सङ्कर्षणः प्रद्युम्नः अनिरुद्धः इति चत्वारो व्यूहाः निर्दिष्टाः वर्तन्ते। एतेपि सृष्ट्यारम्भकाले भगवतः विभूतिविशेषाः एव भवन्ति। तथा च एते अत्र आत्मशब्देन व्यूहशब्देन गृह्यन्ते। तथा च चत्वारो व्यूहाः वासुदेव सङ्कर्षण प्रद्युम्न अनिरुद्धाख्याः व्यूहाः यस्य भवन्ति सः भगवान् चतुर्व्यूहः, चतुर्व्यूहाय नमः इत्येवं प्रयोक्तव्यं। ततः परं चतुर्दंष्ट्रः, चतुर्दंष्ट्रः चतस्रः दंष्ट्राः यस्य सः चतुर्दंष्ट्रः। तत्र नृसिंहरूपं मनसि निधाय इदं नाम प्रयुक्तम् इति स्वीकर्तुं शक्यते। भगवतो नृसिंहस्य एवं दंष्ट्राः चतस्रः आसन् इत्येवम् आलोच्य विग्रहः उक्तः। चतस्रो दंष्ट्राः यस्य सः चतुर्दंष्ट्रः नृसिंहरूपो भगवान् इति स्वीकर्तुं शक्यते। दंष्ट्रा शब्दस्तु दश धातोः निष्पन्नः। दशति अनया, दशति अनया इति दंष्ट्रा। दशति इत्युक्ते दन्तेन निष्पीडयति इत्यर्थः। दशति अनया इति दंष्ट्रा, स्ट्रङ् प्रत्ययः। दश धातोः दंश, दंश धातुः स्वीकर्तव्यः। दंश दशने इति धातूपदेशो दृश्यते। ततः स्ट्रङ् प्रत्यये दंष्ट्रा इति शब्दो भवति। चतस्रो दंष्ट्राः स्त्रीलिङ्गशब्दः दंष्ट्रा इति। दंष्ट्रा दंष्ट्रे दंष्ट्राः चतस्रो दंष्ट्राः यस्य सः चतुर्दंष्ट्रः इति। चतुर्दंष्ट्राय नमः। ततः परं चतुर्भुजः, चतुर्चत्वारो भुजाः हस्ताः यस्य सः चतुर्भुजः। तत्तु प्रसिद्धं शङ्खचक्र आदि शङ्खचक्र गदा पद्मैः गृहीतैः चत्वारो भुजाः भगवतः प्रसिद्धाः। एकैकस्मिन् हस्ते एकैकं स्वीकृत्य भगवतः विग्रहः अस्माभिः वर्ण्यते। तत्र तथा च तदनुसारेण चत्वारो भुजाः यस्य सः चतुर्भुजः इत्येवं विग्रहो वक्तव्यः। भुजशब्दस्तु भुजपरिपालने इति धातोः करणे घञन्तः भुजः इति, अथवा भुज्यते अनेन इति वा भुजः। भुजपरिपालने इति धातुरस्ति। भोजनार्थेपि भुजधातुरस्ति। एवञ्च भक्ष्यते अथवा परिपाल्यते अनेन इति भुजः। परिपाल्यते इत्येव अर्थं स्वीकुर्मः। तथा च परिपालनसाधनम् इति करणार्थे अयं शब्दः निष्पद्यते। येन परिपालनं भवति तत्परिपालनसाधनं भुजः। चत्वारो भुजाः यस्य सः चतुर्भुजः इति रूपं चतुर्भुजाय नमः इति प्रयोगः चतुर्थ्यन्तः प्रयोगः सम्भवति।